नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ओं नमो भगवते रामकृष्णाय। सर्वेषां हार्दं स्वागतं व्याहरामः। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागे बृहदारण्यकोपनिषदः तृतीय चतुर्थाध्याययोः शांकर भाष्यस्य व्याख्यानम् आयोजितं विद्यते। इमां व्याख्यानमालां पवित्र वेद मंत्र पाठेन प्रारभामहे। श्री गुरुभ्यो नमः। हरिः ओम। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सेदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम्। वाग्देव्यै नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासम्
शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविष्णुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः ॐ मेधा देवी जुषमाणा न आगात् विश्वाचे भद्रा सुमनस्यमाना त्वया जुष्टानुदमाना दुरुक्ता बृहद्वदेम विदधे सुवीराः त्वया जुष्ट ऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां म इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना बुभावा धत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवी मेधा सरस्वती सा मां मेधासुरभिर्जुषता स्वाहा मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सा मां मेधासु प्रतीकायुषन्ताम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। सस्वर वेद पाठं कृतवद्भ्यः विभागीय छात्रेभ्यः धन्यवादाः। अस्य व्याख्यानरूपस्य विद्यायज्ञस्य मुख्यः ऋत्विक् व्याख्याता डॉक्टर कुप्पा बिल्वेश शर्मा महोदयः उपस्थितः अस्ति। बिल्वेश शर्मा महोदयस्य हार्दं स्वागतं व्याहरामः। अयं महोदयः सम्प्रति सम्पूर्णानन्द संस्कृत विश्वविद्यालये सहायकाध्यापकत्वेन शास्त्राणि सेवमानः विद्यते। महोदयस्य अनेकेषु शास्त्रेषु गभीरगतिः। महामहोपाध्याय सत्यनारायण शास्त्री कोम्पेल्ल महोदय सकाशात् व्याकरणशास्त्रम् अध्यगीष्ट। महामहोपाध्याय मणिद्रविड शास्त्री महाभागात् अद्वैत वेदान्तम् अध्ययिष्ट। कृष्णयजुर्वेदञ्च क्रमान्तम् वीरभद्र घनपाटि महाभागेभ्यः अध्ययित। कुप्पा वेंकटकृष्णमूर्ति शास्त्रिभ्यः साहित्यशास्त्रम् अधिगतं महोदयेन। एवं बहुषु शास्त्रेषु कृतपरिश्रमः। प्रतिभान्वितः बिल्वेश शर्मा महोदयः विवेकानंद मानित विश्वविद्यालये छात्रान् जिज्ञासून् च उद्दिश्य व्याख्यानं करिष्यति इति अस्माकं महतः प्रमोदस्य अवसरः अयम्।
बृहदारण्यकोपनिषत् दशसु प्रधानोपनिषत्सु अन्यतमा। भगवत्पाद श्री शंकराचार्यैः भाष्यं विरचितम् अस्याः उपनिषदः। तत्र 6 अध्यायाः, तृतीयाध्यायः चतुर्थाध्यायश्च अस्मिन् पर्याये व्याख्यानार्थं स्वीकृतम्। तृतीयाध्याये एव प्रसिद्धम् अन्तर्यामि ब्राह्मणं विद्यते, चतुर्थे ज्योतिर्ब्राह्मणं विद्यते। तृतीयाध्यायस्य पंचमब्राह्मणात् कहोलब्राह्मणात् व्याख्यानम् आरभ्यते। ततः पूर्ववर्ति 4 ब्राह्मणानि अनन्तरम् अन्त्ये व्याख्यास्यन्ते। कुप्पा बिल्वेश शर्मा महोदयस्य पुनः हार्दं स्वागतं व्याहृत्य व्याख्यानम् आरभताम् इति अनुरुन्धे। श्री गुरुभ्यो नमः। एकैश्वर्ये स्थितोऽपि प्रणत बहुफले यस्वयं कृत्तिवासाः कान्ता सम्मिश्रदेहोऽप्यविषयमनसा यः पुरस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु स नस्तामसीं वृत्तिमीशः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। कामान् सम्पूरयिष्यामि मद्भक्तानां कलियुगे इति प्रतिज्ञां कुर्वन्तं वेङ्कटेश्वरमाश्रये। श्रीरामकृष्ण परमहंस परिव्राजक चरणारविन्देभ्यः नमो नमः। एवं विवेकानंद यतिवराय च नमो नमः। मह्यम् एतादृशम् अवकाशं कल्पितवद्भ्यः पुरतः विराजमानेभ्यः अनेकशास्त्रेषु पारंगताः एवमेव स्वकीय भाषाकौशलेन सर्वेषां मनोहारकाः अस्माकं स्वामिपादाः जपसिद्धानन्द सरस्वती महाभागाः तेषां चरणेभ्यः अपि मदीयो नमस्काराः। अहम् अत्र तैः आदिष्टदिशा पंचमाध्याय प्रभृति पंचमब्राह्मण प्रभृति बृहदारण्यकस्य तृतीयाध्यायस्य पंचमब्राह्मण प्रभृति यथा मति गुरूणां वाक्यानि स्मरन् अत्र भवद्भिः सह एकवारं पुनश्चिन्तनेन मदीयां वाणीं संशोध्य वेदान्ते या रुचिः मदीया आसीत् तां रुचिं पुनः इतोपि वर्धयितुम् उत्साहे। तत्र विदितमेव हि सर्वेषां भवतां एतावत्पर्यन्तं अध्यायचतुष्टयं यैः अधीतं तत्र कश्चन परिचयः जात एव स्यात्। आदिम ब्राह्मणत्रयेण साक्षात् उपनिषत् प्रतिपाद्य ब्रह्मस्वरूप प्रतिपादने प्रवेशो न कृतः। तत्पूर्वाङ्गभूत एव कश्चन भागः आदिमैः ब्राह्मणैः निरूपितः। तत्रापि वेदान्तविचारो वर्तते, परन्तु यज्ञानं मुख्यं तज्ज्ञानोपयोगि साधनप्रकरण निरूपणेनैव तद्ब्राह्मणत्रयं समाप्तमिति ग्रहादिग्रह ब्राह्मण साधन निरूपणम् इत्युच्यते। ग्रहादिग्रह रूप साधन प्रतिपादनेन मुक्ति अतिमुक्त्यादि रूप लौकिक साधन निरूपणेन
ते अध्यायाः समापिताः। चतुर्थ ब्राह्मण अध्याय न ब्राह्मण भागः समापितः। चतुर्थ ब्राह्मण प्रभृति तत् यदर्थम् उपनिषदः प्रवृत्ताः तत्स्वरूप प्रतिपादनार्थं प्रयासः श्रुत्या वेदमात्रात् आरब्धः वर्तते। तत्र प्रकृते वयं पंचमे ब्राह्मणे ब्राह्मणम् एवं वर्तते। वयम् अस्य ब्राह्मणस्य पठनावसरे पूर्वब्राह्मणेन सह काञ्चित् सङ्गतिं चिन्तयामश्चेत् स्वारसिकं भवति इति चिन्तयित्वा अहं ब्राह्मणं पठित्वा यावत् सम्भवं पूर्वब्राह्मणेन सह सङ्गतिः अत्र उपपादयितुं प्रयासं करोमि। अत्र मदीयवाग्व्यापारः कश्चन नापेक्षते। बृहदारण्यके तत्रापि तृतीयाध्याये वेदान्ते शङ्करभगवत्पादाः एव अस्माकं पूर्वब्राह्मणेन सह सङ्गतिं प्रदर्शयन्ति। मम रीत्या केवलं सङ्गतिरेव न, वेदान्ते रिसर्च मेथडालजी कथं कर्तव्यम् इत्यत्र भाष्यकाराणां शैली एव अत्र प्रामाणिकी वर्तते। प्रतिब्राह्मणं समापयन्ति। द्वितीय ब्राह्मणस्य आरम्भे आदिमैः वाक्यचतुष्टयैः तथा पूर्वब्राह्मणस्य सम्पूर्णः सारः यः प्रतिपाद्यते तद् वाक्यचतुष्टयं पठ्यते चेत् पूर्वब्राह्मणेन सम्पूर्णेन निगदितः अर्थः एतावान् सुलभो वा इति अत्र आधुनिकपरिभाषायाम् अब्स्ट्राक्ट् इति वदन्ति खलु, तदपेक्षया संस्कृते उपनिषत्सु तत्रापि तत् कथं निर्मातव्यम् इति भाष्यकाराः अत्र शिक्षयन्ति। समयानुसारेण तत् मध्ये मध्ये पश्यामः। निर्वाहकैः स्वामिपादैः आदिष्टदिशा अहं पञ्चमब्राह्मणप्रभृत्येव विचारमारभे। आरम्भदिने कश्चन पूर्वग्रन्थेन सह अपि कश्चन सङ्गतिर्वक्तव्या इत्यभिप्रायेण एते अंशाः उच्यन्ते। पञ्चमं च ब्राह्मणम् एवमारभ्यते। अथः इनं कहोलब्राह्मणमिति तस्य नाम। अथः इनं कहोलः कौशीतकेयः पप्रच्छ याज्ञवल्क्येति होवाच यदेव साक्षादपरोक्षात् ब्रह्म य आत्मा सर्वान्तरस्तम्मे व्याचक्ष्वेति एषत आत्मा सर्वान्तरः कतमो याज्ञवल्क्यः सर्वान्तरः यो अशनाया पिपासे शोकं मोहं जरां मृत्युमत्येति एतं वैतमात्मानं विदित्वा ब्राह्मणाः पुत्रैषणायाश्च वित्तैषणायाश्च लोकैषणायाश्च व्युत्थाय अथ भिक्षाचर्यं चरन्ति। या एव पुत्रेषणा सा वित्तैषणा, या वित्तैषणा सा लोकैषणा, उभे ह्येते एषणे एव भवतः। तस्मात् ब्राह्मणः पाण्डित्यं निर्विद्य बाल्ये न तिष्ठासेत्। बाल्यं च पाण्डित्यं च निर्विद्य अथ मुनिः। अमौनं च मौनं च निर्विद्य अथ ब्राह्मणः। स ब्राह्मणः केन स्याद्येन स्यात् तेनेदृश एव अतोऽन्यदार्थं ततोह कहोलः कौशीतकेयः उपरराम इति अस्य ब्राह्मणस्य स्वरूपं। मया तु इदं ब्राह्मणम् अस्वरमेव पठितं। सस्वरस्तु अस्य भाषिकस्वरः इति व्यवह्रियते। तद्भाषिकस्वरस्यापि प्रयोजनं तस्य उपयोगस्तु अस्माभिः अवश्यं भाष्यादिषु उपयुज्यते। तत्क्रमेण अग्रिम इदानीम् अस्माभिः चिन्तया अग्रे व्याख्यावसरे अस्य भाषिकपाठस्वरेण इदानीं नोचते सायंकालः इति कृत्वा सस्वरपाठो मास्तु इति मया एवं कृतम्। अस्माकं गुरुचरणैः केवलम् उपनिषद्नास्य भाषिकस्वरस्यापि पाठः कारितः इति कृत्वा अत्र भाषिकस्वरस्यापि माहात्म्यं वर्तते। तत्र तदपि अस्य भाष्यस्य
अध्याय ब्राह्मण समाप्ति पर्यन्तं तदपि अत्र चिन्तयामः, तस्य प्रयोजनमपि चिन्तयामः। बन्धनं च मया पूर्वोक्तरीत्या पूर्वब्राह्मणस्य किञ्चित् अब्स्ट्राक्ट् रूपेण संक्षेपरूपेण भाष्यकाराः अत्र उपसंहाररूपं वाक्यं वदन्ति। कथं बन्धनं सप्रयोजनमुक्तं, यस्य बन्धः तस्यापि अस्तित्वम् अधिगतं व्यतिरिक्तत्वं च तस्येदानीं बन्धमोक्षसाधनं ससन्न्यासम् आत्मज्ञानं वक्तव्यमिति कहोलः प्रश्नः आरभ्यते। किं भाष्यकाराः अत्र संगतिं वक्तुमिच्छन्ति? पूर्वम् एतावत्पर्यन्तं बन्धः, बन्धस्य कारणीभूतः पदार्थोऽपि एतावत्पर्यन्तं निरूपितः। कस्य बन्धो भवति, कस्य बन्धो भवति, स च कः, स च वस्तुतः अस्ति वा न वा इत्याद्यपि आशंकाः उदीयात्। ताः सर्वाः आशंकाः निराकृत्य बन्धः यस्य भवति सः कश्चित् वर्तते इति पूर्वप्रश्ने निगदितं वर्तते। यं त्वं पृच्छसि, अस्यैव प्रश्नः अस्यैव अत्यन्तम् उत्कृष्टया रीत्या भगवद्गीताभाष्येऽपि आगच्छति। कस्य अज्ञानम् इति पृष्टे यस्त्वं पृच्छसि तस्य ते इति वदामः इति तत्र भाष्यकारैः अत्यन्तं ससाहित्यं सरसं तद्वाक्यं निगदितं। यस्त्वं पृच्छसि, यस्य अज्ञानमिति कस्य अज्ञानमिति यः त्वं पृच्छसि तस्य ते इति वदामः इति। त्वमे पृष्टा कश्चन त्वमेव प्रसिद्धः खलु, स एव प्रष्टुः या कोटिः सा उत्तिष्ठति खलु, तदेव अज्ञानस्यापि स्थितिं गमयति इति तत्र व्यवस्थापितं। तद्वत् पूर्वाधिकरणे पूर्वब्राह्मणेनापि इदमेव निरूपितं। तस्य अस्ति बन्धः यस्य भवति तस्य अस्तित्वं निरूपितम्। एवमेव ग्रहादिग्रहलक्षण बन्धनात् भिन्नः सः इत्यपि निरूपितम्। देहात् व्यतिरिक्तत्वं तस्य निरूपितं। संसारात् सः विलक्षणः, परन्तु आत्मानं संसारिणं मन्यते इति तु सर्वप्रसिद्धमस्ति। तदेव एतावत्पर्यन्तं निरूपितम्। तथा इदमेव देहेन्द्रियादिसङ्घात एव बन्धः, तस्मात् बन्धात् अयम् अतिरिक्तः। अयं बन्धने तादृशसङ्घातपतितो नास्ति, सङ्घातातिरिक्तः कश्चन वर्तते। इदं च कथं सिद्ध्यति इत्यपि निगदितं। नाम सङ्घातपरार्थन्यायः सः। यतः सङ्घातो वर्तते, सङ्घातः सर्वोऽपि परार्थो भवति, सङ्घातः कदापि स्वार्थो न भवति इति लोकन्यायः। तेन न्यायेन सङ्घातपरार्थन्यायेन सङ्घाताद् बहिर्भूतः, सङ्घातो नाम देहेन्द्रियादिसङ्घातः। एतादृश देहेन्द्रियादिसङ्घातः यदर्थं कार्यं करोति सः कश्चन प्रसिद्धः प्रसिद्ध्यति, तदर्थं उपनिषदः प्रवृत्ताः इति एतावत्पर्यन्तं निरूपितम्। आत्मा यदा देहेन्द्रियादिसङ्घातात् व्यतिरिक्तः स च कश्चन विलक्षणः, देहेन्द्रियादिविलक्षणः कश्चन प्रसिद्ध्यति इत्युक्तं। यत् प्रसिद्ध्यति इति यदा उच्यते सः कीदृशः इति वक्तव्यमस्ति। देहेन्द्रियादिकं तु लोके प्रसिद्धं। देहेन्द्रियात् व्यतिरिक्तत्वमपि कदाचित् कर्मवाक्यपरिशीलनया अपि तत् स्वीकर्तुं शक्यते। यतः स्वर्गादिकं लोकान्तरगमनादिकं प्रतिपाद्यते, तेनापि देहात् व्यतिरिक्तत्वम् अवगन्तुं शक्यते चेदपि यदा इदानीम् उपनिषत्सु अभिमतश्च अभिप्रायः देहात् व्यतिरिक्तः सः देहेन्द्रियाद्यसंस्पृष्टः कश्चिदस्ति इति वैलक्षण्यमस्ति। इति कृत्वा
कर्मवाक्यैः परलौकप्रतिपादनवाक्यैः अवगत देहेन्द्रियाद्यतिरिक्त आत्मतत्त्वापेक्षया इदम् आत्मतत्त्वं विलक्षणं वर्तते। आत्मतत्त्वं द्विविधमिति मया नोच्यते। तत्र एतादृशम् आत्मतत्त्वं विवक्षितमेव नास्ति। देहाद्यतिरिक्तः कश्चन वर्तते, सः शुद्धो वा अशुद्धो वा इति नास्ति। नाम सः देहादिभिः संस्पृष्टो वा असंस्पृष्टो वा इति न आलोच्यते चेदपि तानि वाक्यानि समन्वितानि भवन्ति। इदानीं तु तथा नास्ति। यदा सङ्घातपरार्थन्यायेन देहाद्यतिरिक्तः कश्चन प्रसिद्ध्यतीत्यस्माभिः प्रतिपाद्यते तदा अवश्यं देहेन्द्रियादिविलक्षणः तादृशदेहेन्द्रियादिरहितः निर्गुणपरमात्मैव सिद्ध्यति इति अवश्यं स्वीकर्तव्यम् इति सिद्ध्यति। तादृशस्य मुक्तिगम्यस्य स्वरूपं किम् इति प्रतिपादयितुम् इदं ब्राह्मणम् आरभ्यते। तत्र पूर्वोक्तदिशा अस्मिन् ब्राह्मणे भाष्यम् एवं वर्तते। बन्धनं सप्रयोजनमुक्तं यस्य बन्धस्तस्याप्यस्तित्वमधिगतं व्यतिरिक्तत्वञ्च। इदमेव मया उक्तं, यस्य बन्धः तस्याप्यस्तित्वमवगतम्। इदम् अत्यन्तं स्वारस्यकम्। यस्य बन्धः तस्याप्यस्तित्वमधिगतं देहेन्द्रियादि व्यतिरिक्तत्वञ्च सङ्घातपरार्थादि न्यायेन तस्य इदानीं बन्धमोक्ष साधनं ससन्यासम् आत्मज्ञानं वक्तव्यम् इति कहोलप्रश्नः आरभ्यते। तादृशस्य आत्मनः अस्तित्वम् अवगतं, परन्तु तत् स्वरूपं किम्? यदि तत् स्वरूपं प्रसिद्ध्यति तत् केन उपायेन लम्भनीयम् इति अवश्यं जिज्ञासाद्वयम् अत्यन्तं प्रधानम् उदेति। इदानीं तस्य स्वरूपम् आरम्भे प्रतिपाद्य एतादृशस्वरूपस्य आत्मनः सम्पादनार्थं नाम स्थितिसम्पादनार्थं कीदृशः साधनराशिः वर्तते इत्यपि चिन्त्यते। ससन्यासम् आत्मज्ञानमेव साधनं, तदत्र वक्तव्यमिति इदं ब्राह्मणम् आरभ्यते। अतः एनं कहोलो नाम नामतः कौशीतकेयः कुशीतकस्य अपत्यं कौशीतकेयः पप्रच्छ। अयं याज्ञिकसम्प्रदायः। अस्मिन् अध्याये अस्याम् उपनिषद्यपि वक्तुं शक्यते। वैदिकसम्प्रदायं सर्वं श्रुतिमाता सम्यक् प्रदर्शयति। यदा कश्चित् स्वकीयं नाम वदेत् तदा स्वकीय गोत्रेण सह वक्तव्यमिति वैदिकसम्प्रदायो वर्तते। तत् अस्माभिः ये श्रौते परिश्रमं कृतवन्तः ये ते सर्वे अत्र इमम् अंशं जानन्त्येव। कुशीतकस्य अपत्यं कौशीतकेयः पप्रच्छ याज्ञवल्क्येति होवाच इति पूर्ववत् यदेव साक्षादपरोक्षात् ब्रह्म य आत्मा सर्वान्तरः तम्मे व्याचक्ष्वेति यं विदित्वा बन्धनात् प्रमुच्यते तम्मे व्याचक्ष्व। याज्ञवल्क्यः आह एष त आत्मा इति। भाष्यं पङ्क्तिशः पठामः। कहोलः पृच्छति, कहोलः पृच्छति याज्ञवल्क्य यदेव साक्षात् अपरोक्षात् ब्रह्म य आत्मा सर्वान्तरः तम्मे व्याचक्ष्वेति इति। पूर्वम् उशस्तिना अपि एतदानुपूर्वीक एव प्रश्नः पृष्टः। चतुर्थे अध्याये एवं ब्राह्मणं वर्तते। अतः एनम् उशस्तश्चाक्रायणः पप्रच्छ याज्ञवल्क्येति होवाच यत्साक्षादपरोक्षात् ब्रह्म यत्साक्षादपरोक्षात् ब्रह्म य आत्मा सर्वान्तरः तम्मे व्याचक्ष्व इति। अयमपि कहोलः एवमेव पृच्छति
यत् साक्षात् परोक्षात् ब्रह्म य आत्मा सर्वान्तरः तं मे व्याचक्ष्व इति प्रश्नस्य अनुपूर्वी द्वयोः समावर्तते। यत् साक्षात् परोक्षात् ब्रह्म य आत्मा सर्वान्तरस्तं मे व्याचक्ष्वेति एष त आत्मा सर्वान्तरः इत्यपि समाधानं। कथमो याज्ञवल्क्य सर्वान्तरः इति अग्रिमः प्रश्नः। अत्रापि तथैव समाधानमुक्तम्, एष त आत्मा सर्वान्तरः इति। इदानीं झटिति सर्वस्यापि यत्र शङ्का भवति, पूर्वं प्रश्नः पृष्टः, एकः प्रश्नः पृष्टः उशस्ति चाक्रायणेन उशस्तिना, तत्र समाधानम् इदमेव उक्तम्। पुनः कहोलः आगत्य, कौशीतकेयः कहोलः आगत्य इमामेव शङ्कां करोति, इममेव प्रश्नं करोति, समाधानं पुनस्तदेव उच्यते इति कृत्वा किं प्रश्ने पूर्वम् उशस्तिना यत् पृष्टं तत्र याज्ञवल्क्येन यत् समाधानमुक्तं तत् अनेन अगृहीत्वा पृच्छ्यते वा, अस्य अभिप्रायः कश्चन नूतनः वर्तते वा? नाम अस्य अभिप्रायः श्रुतेः अत्र तात्पर्यं किम् इति अवश्यं जिज्ञासा भवति। तादृश जिज्ञासा व्यदसनाय भाष्यकाराः अत्र विचारमारभन्ते। तत्र प्रश्नस्य भवद्भिः पूर्वब्राह्मण पठनावसरे अत्र प्रतिपदार्थं ज्ञातवन्तः इत्येव चिन्तयामि। अतएव भाष्यकाराः अत्र पुनः तस्य सर्वप्रतिपदं स्वीकृत्य व्याख्यानं न कुर्वन्ति। सौकर्यार्थं तत् पठामश्चेत् पठामः। उशस्तः न किं यत् ब्रह्म साक्षात् अव्यवहितं केनचित् द्रष्टुः अपरोक्षात् अगौणम्। लोके साक्षात् अपरोक्षात् इति पर्यायपदत्वेनैव प्रसिद्धमस्ति। श्रुतौ तु यत् साक्षात् अपरोक्षात् ब्रह्म इति प्रतिपादितं। यतः एवं प्रतिपादितं श्रुतेः तात्पर्यं निरूपणीयं वर्तते। अतः भाष्यकाराः वदन्ति साक्षात् इत्यस्य अव्यवहितम् इत्यर्थः। कस्य अव्यवहितं? द्रष्टुः अव्यवहितं। केनचित् द्रष्टुः अव्यवहितं। केनापि नाम द्रष्टुः साक्षिभूतम् इत्यर्थः। द्रष्टैव इत्यर्थः। यत् सर्वस्यापि पदार्थस्य इदानीं घटः वर्तते, जडभूतः पदार्थः। तस्य ज्ञानार्थं तु इन्द्रियव्यापारः इति कश्चन व्यापारः, तत्र चैतन्यसम्पर्कः इति कश्चन व्यापारः अपेक्षते। परन्तु जीवस्य ज्ञानार्थं तु एतादृशी स्थितिर्नास्ति। अतएव गुरुचरणाः अत्र एकम् उदाहरणं वदन्ति। प्रकोष्ठे घटः अस्ति वा न वा इति पृष्टे छात्रः धावन् तत्र प्रकोष्ठं गतः। तत्र विद्युत् नास्ति चेत् तत्र दीपं प्रज्वाल्य घट आलोकसम्पर्कं च सम्पाद्य गुरुचरणाः अत्र घटो वर्तते इति अवश्यं सूचयति। यद्यत्र घटः स्यात् तद् अवश्यं सूचयति। आलोकसम्पर्कं सम्पाद्य स्वकीय इन्द्रियव्यापारं च कृत्वा तत्र वस्तुस्थितिं जानाति इति विदितमेव। तदा एव हे शिष्या त्वम् आगच्छ इति पृष्टे सः अवश्यम् एवम् इतस्ततः न पश्यति। त्वम् आचार्याः मां त्वम् आगच्छ इति वदन्ति। त्वम् इति यः पदार्थः सः अस्ति वा न वा इति आलोचनां न करोति। झटिति इन्द्रियव्यापारमन्तरा आलोकसम्पर्कमन्तरा अहमस्मि इति अवश्यं ज्ञानं जायमानं वर्तते। इदं कथं सिद्धम् इत्युक्तौ तत् अपरोक्षम् इति कृत्वा यत् साक्षात् द्रष्टुः येन केनापि द्रष्टुः अव्यवहितं तत् केनचित् तत्र घटादिकं यद् वर्तते
तत् अनेकैः वस्तुभिः व्यवहितं वर्तते इति कृत्वा तादृश व्यवधान अपगमेनैव तद्वस्तु अवगन्तुं शक्यते। इदं तु केनचित् द्रष्टुः अव्यवहितं वर्तते इति कृत्वा अस्य ज्ञानार्थं तु प्रकारान्त सामग्र्यन्तरस्य अपेक्षा नास्ति। अत एव अपरोक्षादित्युक्तम्। द्वितीयम् अगौणम् न अगौणम् इति। अगौणम् इत्यनेनापि कश्चन अर्थविशेषः अभिमतो वर्तते। कः सः अर्थविशेषः इत्युक्तौ एकनिमेषम्। व्याख्यात्र एकः अंशः तत्र समीचीनः उक्तः। तत्र श्रोत्र आदित्यादि ब्रह्मवत् श्रोत्र ब्रह्मादिवत् न श्रोत्र ब्रह्मादिवत् इति एकम् अगौणम् यत् साक्षात् अपरोक्षात् ब्रह्म यत् अपरोक्षमित्यस्य अगौणमिति व्याख्यानं कृतम्। अपरोक्षमित्यस्य अगौणमित्यर्थः कथम् आयाति? शब्द किञ्चित् पदद्वयमस्ति इति कृत्वा कथञ्चित् योजिते चेदपि किञ्चित् स्वारस्यं भवेत् खलु इत्युक्तौ तदा वदन्ति अपरोक्षं न प्रत्यगात्मा। इदानीम् उपनिषत्सु विवक्षितः अंशः प्रत्यगात्मनः सर्वात्मत्वं सर्वगतत्वं न प्रत्यगात्मनः सर्वात्मत्वं विवक्षितमस्ति। श्रोत्र आदित्यादि ब्रह्म श्रोत्रे आदित्यादि ब्रह्म इत्यादिषु सगुणं ब्रह्म यद् वर्तते, सगुणं नाम इदानीं सगुणमित्यपि कदाचित् व्यापकं भवेत्। अत्र विवक्षितस्तु अंशः उपासना प्रतिपाद्यः। इदानीम् अग्रे नाम पूर्वेषु अधिकरणेषु सम्पदुपासनं प्रक्रान्तम्। सम्पदुपासनम् अर्थभागव प्रश्ने काचित् सम्पदुपासना प्रक्रान्ता। तादृश सम्पदुपासनेषु इदं किं परिच्छिन्नं स्वरूपं स्वीकृत्यापि तानि ब्राह्मणवाक्यानि योजितानि। इदानीं तादृश ब्रह्म प्रष्टुरपि सः अभिप्रायो वर्तते। भवता पूर्वं यत् आत्मस्वरूपं प्रतिपादितं तद् आत्मस्वरूपम् उपनिषत् प्रतिपाद्यं न इत्यंशस्तु प्रष्टापि जानाति। प्रष्टुरपि तत्र कश्चन क्लारिटी विशेषः वर्तते, परन्तु इतोपि तत्र विशेषं प्रष्टुमिच्छति इति वक्तुमेव अपरोक्षं यत् साक्षात् अपरोक्षात् इति अपरोक्षपदं श्रुत्या प्रयुक्तमस्ति। अत एव भाष्यकारैः अगौणं पूर्वं यादृशम् आत्मस्वरूपम् उपासना प्रतिपादन काले प्रतिपादितं तस्मात् विलक्षणम् आत्मतत्त्वम् अवगन्तुम् इच्छामि, तद् आत्मस्वरूपं न इति श्रोता प्रष्टापि जानाति इत्यमुम् अंशं वक्तुं भाष्यकाराः अत्र गौणम् इति अपरोक्षमित्यस्य अतः अपरोक्षादित्यस्य द्रष्टुः केनापि अव्यवहितम् अगौणं यत् ब्रह्म सः आत्मा प्रत्यगात्मा इति अत्र विवक्षितः अस्ति। मम अभिप्रायः भवद्भिः ज्ञातः इति मन्ये। नाम गौणम् अपरोक्षमित्यस्य अगौणमित्यर्थः साक्षात् शब्दमर्यादया नायाति। पूर्वं परिसमाप्तं यत् प्रकरणं वर्तते तत् प्रकरण पर्यालोचनया अत्र अयमंशः लभ्यते इति अस्माभिः अवगन्तम्। एवं स्थिते यत् साक्षात् अपरोक्षात् ब्रह्म इति पृष्टं तत्र झटिति एष त आत्मा सर्वान्तरः इति याज्ञवल्क्येन समाधानं च उक्तम्। इदानीं पूर्वोक्तरीत्या अत्र एका शङ्का उदेति, किम् उषस्त्वकहोलाभ्याम् एक एव आत्मा पृष्टः किं वा भिन्नौ आत्मानौ तुल्यलक्षणौ भिन्नौ आत्मानौ इति। तत्र भिन्नावित्येव युक्तम्। कुतः? प्रश्नयोः पुनरुक्तत्वोपपत्तेः। अत्र
उशस्त ब्राह्मणे यादृशम् आत्मस्वरूपं पृष्टं तादृश आत्मस्वरूपापेक्षया भिन्नमेव तुल्यलक्षणौ भिन्नौ आत्मानौ पृष्टौ। तत्र अभिप्रायः पूर्वं यः आत्मा प्रक्रान्तः तत्रैव विशेषः अत्र कश्चन विशेषं वक्तुम् अयं प्रश्नो वा अथवा तत्र पृष्टः आत्मा अन्यः अत्र पृष्टः आत्मा अन्यः इति अर्थो वा इति पृष्टे तत्र पृष्टः आत्मा अन्यः अत्र पृष्टः आत्मा अन्यः आत्मा नाम आत्मस्वरूपम् अन्यत् इति यदि एके उभयत्रापि प्रतिपाद्यम् एकमेव तत्त्वम् अभविष्यत् तर्हि पुनरुक्तिः इति एकः दोषः आयाति। पुनरुक्तत्वोपपत्तेः पुनरुक्तिः सति सम्भवे वा यद्यपि उपनिषत्सु पुनरुक्तिः दोषो नास्ति परन्तु अत्र तु दोषो भवति। कुतः यदा आख्यायिकामुखेन श्रुतिः वदति तदा एतादृशी कल्पना न कर्तव्या। तेनापि अयमेव पृष्टः तस्य समाधानं कृतं द्वितीयः कश्चित् योग्यः आगत्य तमेव प्रश्नं पृच्छति चेत् तत्र स्वारस्यं न भवति इति कृत्वा यतः द्वौ योग्यौ समानमेव प्रश्नं कुरुतः तत्र तयोः प्रश्नयोरेव वैलक्षण्यं प्रतिपादनीयं समाधाने च वैलक्षण्यम् अवश्यम् अवगन्तव्यम्। एतादृशो व्यवहारः लोके दृश्यते। द्वौ समान बुद्धिमन्तौ भिन्न भिन्न अभिप्रायेण समानानुपूर्वीक्यमेव प्रश्नान् पृच्छतः दृश्यन्ते। अतः तादृश अभिप्रायः कश्चन विशेषः स्यात् इति वा प्रश्नः। यदि एक एव आत्मा उशस्तकहोलयप्रश्नयोर्विवक्षितः तत्र एकेनैव प्रश्नेन अधिगतत्वात् तद्विषयः द्वितीयः प्रश्नः अनर्थकः स्यात् न च अर्थवादत्वरूपत्वं वाक्यस्य। इदानीम् एकस्य प्रश्नस्य द्वितीयः अर्थवादः इति वक्तुं न शक्यते खलु। विधिसमभिव्याहारे अस्य वाक्यस्य अर्थवादत्वकल्पनायामपि तत्र काचित् युक्तिः स्यात्। अत्र विधिसमभिव्याहारः कोऽपि नास्ति। विधिर्वा निन्दा वा कापि न दृश्यते कोऽपि न दृश्यते इति कृत्वा अत्र अर्थवादत्वरूपत्वम् अस्य वक्तुं न शक्यते इति कृत्वा तस्मात् भिन्नौ एव आत्मानौ क्षेत्रज्ञ परमात्माख्यौ इति केचित् व्याचक्षते। उशस्तिना जीवविषये प्रश्नः पृष्टः इदानीं परमात्मविषये प्रश्नः क्रियते। अतएव भिन्नौ आत्मानौ तुल्यलक्षणौ इत्युक्तं भाष्यकारैः। तुल्यलक्षणो इत्यनेन वस्तुतः एकस्वरूपौ परन्तु अत्र अनयोर्विवक्षाभेदः वर्तते इत्यभिप्रायेण पूर्वस्मिन् एकेन अनेन इदं निश्चेतुं न शक्यते उशस्तिना जीवविषयकः एव इदानीं कहोलेन परमात्मविषयकः इति न अन्यतरेण अन्यत् पृष्टम् इति केचन व्याख्यानं कुर्वन्ति। तद्व्याख्यानम् एते खण्डयन्ति। तन्न हरि ओम महोदय इति प्रतिज्ञानात् एषत आत्मेति हि प्रतिवचने प्रतिज्ञातम् न च एकस्य कार्यकारणसङ्घातस्य द्वौ आत्मानौ उपपद्येते। एको हि कार्यकरणसङ्घातः एकेन आत्मना आत्मवान्। अद्य अल्पारम्भः क्षेमकरः इति न्यायमनुसृत्य अद्य अहम् अत्रैव विरमामि। श्वः प्रभृति ससमयं वयं प्रविशामः। भाष्यं सपङ्क्ति वेगेन पठामः। भवतां शुश्रूषूणां सर्वेषां मदीयं नमस्कारं निवेद्य स्वामिपादां सूचयामि। अद्यतनव्याख्यानम् अल्पैरेव वाक्यैः समापयितुम् अनुमतिं दद्युः इति। श्वः प्रभृति अस्य विचारम् इतोपि वेगेन कुर्मः। इदं कहोलब्राह्मणं तु अत्यन्तं स्वारसिकम्।
सर्वोऽपि उपनिषत्सारः अत्रैव अस्ति। स्वामिपादैरपि आरम्भे एव समीचीनघट्टः दत्तः। तत्र तृतीयाध्यायस्य सम्पूर्णस्यापि सारः अत्र अस्मिन् पादे अवश्यं दृश्यते। अस्मिन् ब्राह्मणे इतोपि बहु समीचीनं। स्वामिपादः नमस्कारः। महान् सन्तोषः, धन्यवादः। एवं श्वः प्रभृति भवन्तः अनुवर्तन्ताम्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।